ॐ अथ श्री मृत्युञ्जयस्तोत्रम्। नन्दिकेश्वर उवाच। कैलासस्योत्तरे शृङ्गे शुद्धस्फटिकसन्निभे तमोगुणविहीने तु जरामृत्युविवर्जिते सर्वतीर्थास्पदाधारे सर्वज्ञानकृतालये कृताञ्जलिपुटो ब्रह्मा ध्यानासीनं सदाशिवं प्रपच्छाप्रणतो भूत्वा जानुभ्यामवनिं गतः सर्वार्थसम्पदाधारो ब्रह्मा लोकपितामहः। ब्रह्मोवाच केनोपायेन देवेश चिरायुर्लोमशोऽभवत् तन्मे ब्रूहि महेशान लोकानां हितकाम्यया। श्रीसदाशिव उवाच। शृणु ब्रह्मन् प्रवक्ष्यामि चिरायुर्मुनिसत्तमः सञ्जातो कर्मणा येन व्याधिमृत्युविवर्जितः तस्मिन्नेकार्णवे घोरे सलिलौघपरिप्लुते कृतान्तभयनाशाय स्तुतो मृत्युञ्जयः शिवः। तस्य संकीर्तनान्नित्यं मृत्युविवर्जितः त्वमेव कीर्तयन् ब्रह्मन् मृत्युं जेतुं न संशयः। लोमश उवाच। देवाधिदेव देवेश सर्वप्राणभृताम्बर प्राणिनामपि नाथस्त्वं मृत्युञ्जय नमोऽस्तु ते। देहिनां जैवभूतोऽसि जीवो जीवस्य कारणं जगतां रक्षकस्त्वं वै मृत्युञ्जय नमोऽस्तु ते। हेमाद्रिशिखराकार सुधावीचि मनोहर पुण्डरीकपरं ज्योतिर्मृत्युञ्जय नमोऽस्तु ते। ध्यानाधार महाज्ञान सर्वज्ञानैककारण परित्रातासि लोकानां मृत्युञ्जय नमोऽस्तु ते। निहतायेन कालेन सदेवासुरमानुषाः गन्धर्वाप्सरसश्चैव सिद्धविद्याधरास्तथा साध्याश्च वसवो रुद्रास्तथाश्विनी सुता बुभौ मरुतश्च दिशो नागाः स्थावराजङ्गमास्तथा अनङ्गेन मनोजेन पुष्पचापेन केवलं जितः सोऽपि त्वया ध्यानान् मृत्युञ्जय नमोऽस्तु ते। ये ध्यायन्ति परां मूर्तिं पूजयन्त्यमराधिप न ते मृत्युवशं यान्ति मृत्युञ्जय नमोऽस्तु ते। त्वमोङ्कारोऽसि वेदानां देवानां च सदाशिवः आधारशक्तिः शक्तीनां मृत्युञ्जय नमोऽस्तु ते। स्थावरे जङ्गमे वापि यावत् तिष्ठति मेदिनी जीवत्वित्याह लोकोऽयं मृत्युञ्जय नमोऽस्तु ते। सोमसूर्याग्निमध्यस्थ व्योमव्यापिन् सदाशिवः कालत्रय महाकाल मृत्युञ्जय नमोऽस्तु ते। प्रबुद्धे चाप्रबुद्धे च त्वमेव सृजसे जगत् सृष्टिरूपेण देवेश मृत्युञ्जय नमोऽस्तु ते। व्योम्नि त्वं व्योमरूपोऽसि तेजः सर्वत्र तेजसि प्राणिनां ज्ञानरूपोऽसि मृत्युञ्जय नमोऽस्तु ते। जगज्जीवो जगत्प्राणः स्रष्टा त्वं जगतः प्रभुः कारणं सर्वतीर्थानां मृत्युञ्जय नमोऽस्तु ते। नेता त्वमिन्द्रियाणां च सर्वज्ञानप्रबोधकः साङ्ख्ययोगश्च हंसश्च मृत्युञ्जय नमोऽस्तु ते। रूपातीतः सुरूपश्च पिण्डस्थापदमेव च चतुर्युगकलाधार मृत्युञ्जय नमोऽस्तु ते। रेचके वह्निरूपोऽसि सोमरूपोऽसि पूरके कुम्भके शिवरूपोऽसि मृत्युञ्जय नमोऽस्तु ते। क्षयं करोसि पापानां पुण्यानामपि वर्धसं हेतुस्त्वं श्रेयसां नित्यं मृत्युञ्जय नमोऽस्तु ते। सर्वमायाकलातीत सर्वेन्द्रियपरावर सर्वेन्द्रियकलाधीश मृत्युञ्जय नमोऽस्तु ते। रूपं गन्धो रसः स्पर्शः शब्दः संस्कार एव च त्वत्तः
प्रकाश एतेषां मृत्युञ्जय नमोऽस्तु ते। चतुर्विधानां सृष्टीनां हेतुस्त्वं कारणेश्वर भावाभावपरिच्छिन्ना मृत्युञ्जय नमोऽस्तु ते। त्वमेको निष्कलो लोके सकलं भुवनत्रयम् अतिसूक्ष्मातिरूपस्त्वं मृत्युञ्जय नमोऽस्तु ते। त्वं प्रबोधस्त्वमाधारस्त्वबीजं भुवनत्रयं सत्त्वं रजस्तमस्त्वं हि मृत्युञ्जय नमोऽस्तु ते। त्वं सोमस्त्वं दिनेशश्च त्वमात्मा प्रकृतेः परः अष्टत्रिंशत्कलानाथ मृत्युञ्जय नमोऽस्तु ते। सर्वेन्द्रियाणामाधारः सर्वभूतगणाश्रयः सर्वज्ञानमयानन्त मृत्युञ्जय नमोऽस्तु ते। त्वमात्मा सर्वभूतानां गुणानां त्वमधीश्वरः सर्वानन्दमयाधार मृत्युञ्जय नमोऽस्तु ते। त्वं यज्ञः सर्वयज्ञानां त्वं बुद्धिर्बोधलक्षणा शब्दब्रह्मा त्वमोङ्कारो मृत्युञ्जय नमोऽस्तु ते। श्रीसदाशिव उवाच एवं संकीर्तयेत्यस्तु शुचिस्तद्गतमानसः भक्त्या शृणोति यो ब्रह्मन् न स मृत्युवशो भवेत् न च मृत्युभयं तस्य प्राप्तकालं च लङ्घयेत् अपमृत्युभयं तस्य प्रणश्यति न संशयः व्याधयो नोपपद्यन्ते नोपसर्गभयं भवेत् प्रत्यासन्नान्तरे काले शतैकावर्तने कृते मृत्युर्न जायते तस्य रोगान्मुञ्चति निश्चितं पञ्चम्यां वा दशम्यां वा पौर्णमास्यामथापि वा शतमावर्तयेद्यस्तु शतवर्षं सजीवति तेजस्वी बलसम्पन्नो लभते श्रियमुत्तमां त्रिविधं नाशयेत् पापं मनोवाक्कायसम्भवम् अभिचाराणि सर्वाणि कर्माण्यथर्वणानि च क्षीयन्ते नात्र सन्देहो दुःस्वप्नं च विनश्यति इदं रहस्यं परमं देवदेवस्य शूलिनः दुःखप्रणाशनं पुण्यं सर्वविघ्नविनाशनम् इति श्रीशिवब्रह्मसंवादे श्रीमृत्युञ्जयस्तोत्रं सम्पूर्णम्।